ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಮೈ ಫುಡ್ ಆ್ಯಂಡ್ ಸ್ಪಿರಿಚ್ಯಾಲಿಟಿ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ ಸ್ನೇಹಿತರೆ ಓಂ ನಮ ಶಿವಾಯ ಸೋಮವಾರದ ಶುಭಾಶಯಗಳು ಸ್ನೇಹಿತರೆ ಎಲ್ಲರಿಗೂ ನಾನಿವತ್ತು ಶಿವಪಂಚಾಕ್ಷರಿ ಮಂತ್ರವನ್ನು ಹೇಳ್ತೀನಿ ನೀವು ಅದನ್ನು ನೋಡಿಕೊಂಡು ಹೇಳಿ ಆ ಶಿವನ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗರಿ ಶಿವಪಂಚಾಕ್ಷರಿ ಸ್ತೋತ್ರ ಓಂ ನಮ ಶಿವಾಯ नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गराघाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनीसलिलचन्दनचिताय नन्दीश्वरप्रमथनाथमहेश्वराय बहुपुष्प बहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरीवदनाक्षरं वृन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय ऋषभध्वजाय तस्मै शिखराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमर्या मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यज्ञस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै अखराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं यः पठे सन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते हर हर महादेव थेङ्क्स् फार् वाचिङ्ग् एल् नमस्कारः जय